सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन ग्रामः, तत्र कश्चित् भिक्षुकः वसति स्म। एकदा सः खिन्नमनस्कः सन् मार्गपार्श्वे अतिष्ठत्। तदा सहसा कश्चन स्वर्णरथः आकाशात् तत्र अवतीर्णः। तस्मिन् देवपुरुषः कश्चित् उपविष्टः आसीत्। तस्य दर्शनेन नितान्तं हृष्टवान् भिक्षुकः चिन्तितवान् यत् अद्य मम भिक्षावृत्तितः विमुक्तिः भवेत् इति। परन्तु विधिना अन्यदेव चिन्तितम् आसीत्। देवं कमपि वरं याचेयम् इति यावत् भिक्षुकः अचिन्तयत्, तावता स्वयं देवः एव भिक्षुकात् भिक्षाम् अयाचत। अनेन भिक्षुकः विस्मितः अभवत्। तस्य सर्वे स्वप्नाः भग्नदर्पणवत् शतधा भग्नाः अभवन्। सः महता खेदेन तिरस्कारभावेन च स्वभिक्षास्यूतात् एकं तण्डुलकणं देवाय यच्छन्, तण्डुलाः मम भोजनाय अपेक्ष्यन्ते, ते च मया भिक्षावृत्तितः प्राप्ताः। यत् अस्ति तत् अत्यल्पमेव, ततः एव किं दीयेत? तथापि भवता याचितम् इत्यतः साङ्केतिकरूपेण एकं तण्डुलकणं ददामि, स्वीकरोतु तावत् इति अवदत्। देवः किञ्चित् विहस्य तं तण्डुलकणं स्वीकृत्य अन्तर्हितः अभवत्। भिक्षुकः अपि स्वस्य दौर्भाग्यं निन्दन् वासस्थानं प्राप्तवान्। रात्रिः समायाता। भिक्षुकः सङ्गृहीतं भिक्षाराशिं स्यूतात् बहिः निष्कासितवान्। तदवसरे तस्मिन् कश्चित् सुवर्णतण्डुलकणः तेन अवलोकितः। ततः आश्चर्यान्वितः सः स्वगतमकथयत्, अहो, कीदृशः मूर्खः अहं! मया देवाय एकः एव धान्यकणः दत्तः। मुष्टिपरिमितं धान्यं यदि अहम् अदास्यं तर्हि तावत् सुवर्णधान्यमेव प्राप्स्यम्। तेन महान् धनिकः अपि अभविष्यम् इति। अत एव उच्यते प्रदानम् आदानात् अधिकतरं स्यात् इति।